శ్రీ జమలమడక సూర్యనారాయణమహోదయం అహం ప్రార్థయామి స్వవాక్యార్థముపస్థాపయితుం. నమస్తభాయై. ఓం పాశేక్షుచాపౌ మధుపూర్ణపాత్రం మహాంకుశం పుష్పశరం వరంచ కరైర్దధానాం అరుణాం త్రినేత్రాం కామేశ్వరీం నిత్యమహం భజామి. అద్యహం న్యాయసూత్రమనురుధ్య తత్ర ఛలం నామ కిం, తస్య ప్రభేదాः के, తస్య చ వస్తుగత్యా న్యాయసూత్రే ఉపదేశः కుత్ర కృతः इति వదిష్యామి. తత్ర ప్రథమం సూత్రం ఏవమస్తి: ప్రమాణ ప్రమేయ సంశయ ప్రయోజన దృష్టాంత సిద్ధాంతావయవతర్క నిర్ణయవాద జల్ప వితండా హేత్వాభాసచ్చల జాతి నిగ్రహస్థానానాం తత్వజ్ఞానాన్నిశ్రేయసాధిగమః ఇతి. తత్ర నిశ్రేయసపదం మోక్షపరం వర్తతే. అస్మిన్ దర్శనే మోక్షః నామ ఆత్యంతిక దుఃఖ నివృత్తిః ఇతి. ద్వితీయే ఏవ సూత్రే దుఃఖజన్మ ప్రవృత్తి దోషమిథ్యాజ్ఞానానాముత్తరోత్తరాపాయే తదనంతరాపాయాదపవర్గః ఇతి అపవర్గశబ్దేన నిశ్రేయసమేవ అభిప్రేతమస్తి. స చ మోక్షః. తత్ర కశ్చన విచారः కృతः: కథం వా ప్రథమసూత్రస్య ద్వితీయసూత్రస్య చ సంబంధः, ఏవం మిథ్యాజ్ఞానేన సహ అన్యేషాం కథం వా సంబంధः వర్తతే ఇత్యేవం సర్వం తత్ర బహు విచారితం వర్తతే. సూక్ష్మరూపేణ వక్తవ్యం చేత్ తత్ర దుఃఖస్య ఆధారం శరీరస్య లాభः एव, नाम జన్మప్రాప్తిः एव దుఃఖస్య ప్రారంభస్థానం. అతः జన్మనः ప్రాప్తిः, అగ్రిమజన్మనः ప్రాప్తిः యథా మా భూత్ తథా అస్మాభిः అత్ర కశ్చన వ్యాపారः కరణీయः ఇతి. తత్ర ప్రథమసోపానం ఏవమస్తి: తత్వజ్ఞానం ఇతి. తస్య భావः తత్వం, తత్వంచ తజ్ఞానంచ తత్వజ్ఞానం ఇతి రీత్యా తత్ర అర్థः స్వీకర్తుం శక్యతే. అథవా తత్వానాం జ్ఞానం ఇతి వా తత్ర అర్థः స్వీకర్తుం శక్యతే. తర్హి సతస్య సద్భావः అసతస్య అసద్భావः ఇత్యపి తత్వశబ్దస్య వ్యుత్పత్తిः వాత్సాయన భాష్యే దృశ్యతే. ఏవం నామ వస్తుగత్యా యద్వర్తతే తదేవ తత్వం భవతి. తర్హి అస్మిన్ దర్శనే తస్య తత్వస్య స్థాపనం అథవా ప్రతిజ్ఞా కథం వా క్రియతే, కథం తత్వస్య ఉత్పత్తిర్భవతి, అస్మాభిः తత్వం కథం వా జ్ఞాయతే इति चेत् पदार्थानां संरचनायाम् एवं जानीमः. प्रायशः सर्वेपि पदार्थाः तत्र वादेन सम्बद्धाः इति ज्ञातुं शक्यते. तत्र आदौ अस्माभिः वादः नाम कः इति ज्ञातव्यं भवति. वादः, जल्पः, वितण्डा इति एतत् त्रितयमपि कथायाम् अन्तर्गच्छति. कथा नाम पूर्वोत्तरवाक्यसन्दर्भः, पक्षप्रतिपक्षयोः पूर्वोत्तरवाक्यसन्दर्भः इति. नाम उभययोः वाक्ययोः सन्दर्भः नाम संश्लेषः यत्र भवति, यत्र च तयोः द्वयोः मध्ये अभिप्रायभेदश्च वर्तते, तादृशसन्दर्भे यादृशवाक्यप्रयोगः क्रियते तस्य कथा इति नाम. इयञ्च कथा त्रिविधा वर्तते: वादः, जल्पः, वितण्डा इति. तत्र वादः कुत्र भवति? यत्र सत्यसंस्थापनम् एव परमं लक्ष्यं वर्तते. सत्यं किम् इति जिज्ञासा वर्तते उभययोः अपि पक्षप्रतिपक्षयोः, तत्र एव वादः भवति. एवं जल्पः, वितण्डा अनयोश्च विजयः एव परमप्रयोजनम्. एकत्र सत्यसंस्थापनम्, अन्यत्र विजयः इति. तर्हि छलस्य वस्तुगत्या विनियोगः वादे नास्ति. तथापि वादं सम्यक् अज्ञात्वा जल्पवितण्डयोः ज्ञानं न सम्भवति इत्यतः अवश्यम् अस्माभिः किञ्चिदिव वादः नाम कः इति ज्ञातव्यं. ततः पूर्वं तत्त्वसंस्थापनमेव मिथ्याज्ञानभञ्जनात् अग्रे मोक्षसाधनं भवति.
इत्यतः अस्य तत्त्वस्य संस्थापनमपि वादेनैव कर्तव्यम् इति परोक्षतया तत्र ऋषिभिः उक्तं। वयं पदार्थान् पश्यामश्चेत् प्रायशः सर्वेपि वादेन सम्बद्धाः एव। वाद असम्बद्धः पदार्थः अत्र नास्त्येव। साक्षात् केचन सम्बद्धाः, परम्परया अन्ये सम्बद्धाः। प्राधान्येन पश्यामश्चेत् प्रमाण इति कोटौ बहवः आगमिष्यन्ति। प्रमाणे तत्रापि विशिष्य अनुमाने बहवः अन्तर्गच्छन्ति। वादे प्राधान्येन अनुमानस्येव प्रयोगः वर्तते। यतोहि यत् सर्वमस्माभिः प्रत्यक्षतया ज्ञायते तत्र विवदितुं किमपि नास्ति। यद् भवद्भिः ज्ञायते तदेव मयापि ज्ञायते इत्यतः तत्र विवाद एव नास्ति। किन्तु अनुमानं यत्र प्रमाणं भवति तत्रैव विवादः भवति इत्येतत् सर्वं मनसि निधाय वयम् एकवारं वादः नाम कः इति पश्यामः। तत्र प्रमाणतर्कसाधनोपालम्भः सिद्धान्ताविरुद्धः पञ्चावयवोपपन्नः पक्षप्रतिपक्षपरिग्रहः वादः इत्युक्तं। पक्षः प्रतिपक्षः नाम तत्र अस्माभिरपि ज्ञायते पूर्वपक्षः उत्तरपक्षः, एवं रीत्या पक्षः प्रतिपक्षः। परिग्रहः नाम अभ्युपगमव्यवस्था। तत्र वादे काचन व्यवस्था भवति। वादी किञ्चित् वदति, किञ्चित् कालं तत्र विरामः भवति, प्रतिवादी किञ्चित् वदति। नाम इयम् एका अभ्युपगमव्यवस्था वर्तते। यतोहि वादिना एवं प्रतिवादिना च अन्त्यतो गत्वा सत्यं किम् इत्येव अन्वेषणीयं वर्तते इत्यतः तत्र काचन व्यवस्था वर्तते, काचन मर्यादा अस्ति इति पक्षप्रतिपक्षपरिग्रहः वादः। अत्र अन्यद्विशेषणं वर्तते यत् पञ्चावयव उपपन्नः इति, सिद्धान्त अविरुद्धः इति, प्रमाणतर्कसाधनोपालम्भः इति च। आदौ वयं पश्यामः पञ्चावयव उपपन्नः इति। पूर्वमेव अस्माभिः ज्ञातं यत् प्रत्यक्षेण यद् ज्ञायते तत्र विवादः एव नास्ति। अतः अवश्यम् अनुमानेनैव सत्यस्य स्थापनं करणीयं। तत्रापि विशिष्य पञ्चावयवानाम् उपयोगः करणीयः। नाम प्रतिज्ञा हेतु उदाहरण उपनय निगमनानां तत्र उपयोगः करणीयः एव। द्वितीयं वर्तते सिद्धान्त अविरुद्धः इति कश्चन विशेषः वर्तते। तस्य किमर्थं प्रकृते संस्थापनम्? एकं वर्तते अत्र काचन मर्यादा व्यवस्थापिता वर्तते। भवतां यः सिद्धान्तः वर्तते तस्य मया किञ्चित् गौरवं दीयते। मदीयसिद्धान्तः कश्चन वर्तते, तत्र भवन्तः अपि गौरवं दास्यन्तु इति एका मर्यादा, इति एकः अर्थः। अन्यः अर्थः यत् भाष्ये उक्तः वर्तते, अत्र हेत्वाभासानामपि स्वीकारः कर्तुं शक्यः इति। एतत् किमर्थं विशिष्य उच्यते इति चेत्, सूत्रे अन्यत्र हेत्वाभासानां स्वीकारः करणीयः इति नास्ति। यतोहि प्रमाणतर्कसाधनोपालम्भः इति एकः भागः वर्तते। प्रमाणैः साधनं, तर्केण उपालम्भः। उपालम्भः नाम प्रतिषेधः इत्यर्थः। तर्हि तर्केणैव प्रतिषेधः करणीयः खलु। तर्हि हेत्वाभासानां तत्र वादे अन्तर्भागत्वं नास्ति इति कदाचित् स्यात्। किन्तु हेत्वाभासानाम् उपस्थापनम् अवश्यम् अपेक्षितमेव। यतोहि इयं कथा नाम पूर्वोत्तरवाक्यसन्दर्भः तावत्पर्यन्तं चलति यावत्पर्यन्तम् एकः विषयः सत्यं नाम एकः पक्षः सत्यं, द्वितीयः पक्षः मृषा इति यावत्पर्यन्तम् अस्माभिः न संस्थाप्यते तावत्पर्यन्तम् इयं कथा चलत्येव। तर्हि एतत् संस्थापनार्थम् अस्माभिः अवश्यं हेत्वाभासानां प्रयोगः करणीयः एव भवति। हेत्वाभासप्रयोगेणैव भवद्भिः प्रयुक्तः हेतुः विरुद्धः, सम्यक् नास्ति इत्यादि व्यवहारः भवति। तेन मया उक्तः विषयः अथवा वादिना प्रतिपादितः विषयः संरक्षितः भवति इत्यतः तत्र हेत्वाभासानामपि प्रयोगः करणीयः इति। अयं पक्षः यदि न स्वीक्रियते, हेत्वाभासानां वादे हेत्वाभासानां प्रयोगः कर्तव्यः इत्युक्ते
इदानीं मया वादः आरभ्यते क्रियते मया हेत्वाभासः प्रयोक्तः न न न न न इदानीं भवद्भिः किञ्चित् उच्यते आत्मा नित्यः इति भवद्भिरुच्यते अहं वदामि आत्मा न नित्यः शरीरमेव आत्मा इति वदामि इदानीं भवद्भिः कश्चन अतः प्रतिवादिनि प्रतिपक्षिणा प्रयुक्ते हेत्वाभासत्वं मया उद्भावयितुं शक्यते एतत् किमर्थं विशिष्य उच्यते इति चेत् वस्तुगत्या हेत्वाभासानां विनियोगः निग्रहस्थानेषु भवति निग्रहस्थाने अन्तर्गततया हेत्वाभासाः सन्ति तेषां जल्पे वितण्डायामेव प्रयोगः वस्तुगत्या भवति किन्तु वादे न भवतीति प्रायशः अर्थः स्यात् अस्य एवं रीत्या व्याख्यानं न कृतं चेत् वक्तव्यं भवति अन्या गतिर्नास्ति अनुमानस्य पृथक् प्रामाण्यम् अस्ति वा न वा अवश्यं वक्तव्यं किन्तु सूत्रे न किन्तु करणीयमेव वादिनापि कदाचित् करणीयं परस्परं करणीयं भवति तत्र पुनः परीक्षा भवति कीदृश हेत्वाभासः तिष्ठति कीदृशः न तिष्ठति एतत् सर्वं सूत्रतः न लभ्यते व्याख्यान नाम भाष्यादेव सिद्धान्ताविरुद्ध इति विशेषणस्य व्याख्यायाम् अयं विशेषः लभ्यते एतत् सर्वमपि वस्तुगत्या मनसि निधाय अस्माभिः अग्रे गन्तव्यं भवति यतोहि जल्पः नाम यथोक्तोपपन्नः नाम पूर्वं यदुक्तं तत्सर्वं स्वीकृत्य छलजाति निग्रहस्थान साधनोपालम्भः जल्पः मम प्रतिज्ञा एवमासीत् छलं नाम किं तस्य प्रभेदाः के इति इदानीम् एतद् न वदामि चेत् वादः नाम कः इति न वदामि चेत् जल्पे आगन्तुं न शक्यते इत्यतः किञ्चिदिव उक्तं यथोक्तोपपन्नः नाम वादे यद्यदुक्तं तत्सर्वं जल्पेऽपि भवति अन्यत् किम् अधिकं भवति इति चेत् छलजातिनिग्रहस्थान साधनोपालम्भः इति छलेन जात्या निग्रहस्थानैः च साधनम् उपालम्भः च यत्र क्रियते स जल्पः इति जल्पस्य परमं प्रयोजनं किम् इति चेत् विजयप्राप्तिरेव तत्र सत्यं किम् इति संस्थापनीयमिति नास्ति भवदपेक्षया अहम् उत्कृष्टः अहं विजयवान् इति संस्थापनमेव तत्र प्रयोजनं भवति इति तत्र तर्हि छलं नाम किम् इति आदौ इदानीं वादकाले इदानीं जल्पः प्रयुक्तश्चेत् पार्श्वस्थाः सर्वेपि विद्वांसः तं विजेतुम् अयं जल्पं करोति इति न दूषयन्ति वा प्रयोक्तव्यः इति इत्युक्ते विजयार्थं जल्पः प्रयुज्यते इदानीं कश्चन अहम् अस्मि अहं सत्यसंस्थापनार्थं वादे प्रविष्टः मम विरोधी झटिति गेर् चेञ्ज् करोति सः जल्पे प्रविशति चेत् मयापि जल्पमार्गेणैव गत्वा तस्य पराजय वादः करणीयः किन्तु इदानीं पश्यन्तु यदि मम विरोधी जल्पे प्रविशति इदानीं सत्यं किम् इति न मुख्यम् अस्ति सत्यं किम् इति न मुख्यं तस्य अपजयः एव इदानीं मम प्रयोजनं मम अपजयः तस्य प्रयोजनं भवति विवादः चलति अनन्तरं कश्चन पराजितः भवति तदनन्तरं कदाचित् एवं पराजयः जातः वस्तुगत्या इदं सत्यम् इति वादस्य पुनः कदाचित् सम्भवति एतत् सर्वं सत्यसंस्थापकेनापि ज्ञातव्यं भवति यतोहि सत्यसंस्थापकः सर्वदा सर्वे शुद्धचित्तयः इति स्थित्वा स्वयमेव किञ्चित् करोति चेत् अस्य अन्तिमलक्ष्यं कदाचित् न प्राप्नुयात् इत्यतः जल्पे छलादीनां प्रयोगः अस्ति तत्र छलं नाम किम् तत्र वचनविघातः अर्थविकल्पोपपत्त्या छलम् इत्युक्तम् अर्थविकल्पाः नाम पदानां वाक्यानां वा बहवः अर्थाः विकल्प्यन्ते एव तस्य स्वभावः एकस्य वाक्यस्य एकः एव अर्थः इति नास्ति अत एव इदानीमपि उपनिषदां सर्वेषां बहवः अर्थाः इदानीमपि नूतनतया आगच्छन्तः एव सन्ति अतः
अर्थबाहुल्यमिति नैसर्गिकः कश्चन विशेषः वर्तते भाषायाः सर्वासामपि भाषाणाम् इयं स्थितिः वर्तते। इदानीं छलं तत्र वचनविघातार्थम् अर्थविकल्पस्य विनियोगः यत्र क्रियते तत्र छलम् इति। वचनविघातः नाम कः? इदानीम् अस्य सर्वस्यापि विनियोगः कुत्र? कथायामेव। नाम पक्षः वर्तते, प्रतिपक्षः च वर्तते, उभयोः मध्ये कश्चन संवादः चलति, तत्र प्रतिवादिना उक्तवाक्यस्य विरोधः मया अर्थविकल्पं प्रतिपाद्य क्रियते चेत् तच्छलं भवति। एतदेव यदि वादे करणीयं चेत् वादे कथं वा प्रतिवादिनः विरोधः क्रियते? हेत्वाभासेन क्रियते। भवता उक्तः हेतुः सम्यक् नास्ति, भवता उक्तः दृष्टान्तः सम्यक् नास्ति, हेतुसाध्ययोर्मध्ये व्याप्तिः न सम्यक् दृश्यते इत्येवं रीत्या वादे भवति चेत् अत्र तथा नास्ति। छलेन वक्ररीत्या तात्पर्यं संस्थाप्य तत्र कथञ्चित् डैवर्षन् इति वदन्ति आङ्ग्लभाषायाम्। एवमेव भोः, यत्र भवद्भिः उक्तप्रकारेण भवद्भिः यदुक्तं तत्सत्यम् इति वयं नाङ्गीकुर्मः चेत् सत्यं किम् इति पृच्छ्यते चेत् अस्माभिः तेनापि समाधानं नोच्यते। सः अस्ति वैतण्डिकः, जल्पस्य अनन्तरं जल्पवादिनः अनुयायी अस्ति, सहायकः, वैतण्ड्येन प्रवर्तयति इति वैतण्डिकः। अतः परपक्षप्रतिषेधः एव तस्य आशयः। चेत् तस्य स्वमतस्थापनमस्ति वा इति चेत् अस्ति इति वक्तुमपि नास्ति। तथा अस्ति। तर्हि इदं छलं यद्वर्तते तत् त्रिविधं वर्तते। वाक्छलं, सामान्यच्छलम्, उपचारच्छलं चेति। वाक्छलं, सामान्यच्छलम्, उपचारच्छलं चेति छलं त्रिविधं वर्तते। अत्र सर्वत्रापि शक्तिलक्षणादीनाम् उपयोगः क्रियते। तद् अहम् एकैकं सूत्रपुरस्सरं व्यवस्थापयामि। तत्र अविशेषाभिहिते अर्थे वक्तुरभिप्रायाद् अर्थान्तरकल्पना वाक्छलम्। अविशेष अभिहिते अर्थे वक्तुरभिप्रायात् अर्थान्तरकल्पना। वक्तुः कश्चन अभिप्रायः वर्तते, तादृश अभिप्रायापेक्षया अन्य अभिप्रायकल्पना नूतनतया यत् कल्प्यते तत् वाक्छलम् इति। अविशेषाभिहिते अर्थे इति कश्चन विशेषः वर्तते। नाम यत्र शब्दानां नानार्थकत्वं वर्ति, नाम नानाशक्तिकस्थले एकस्यैव शब्दस्य बहवः अर्थाः भवन्ति। तत्र वक्तुः कश्चन अभिप्रायः वर्तते, नाम कुत्रचित् शक्यतावच्छेदकविशिष्टे अस्य तात्पर्यं वर्तते, किन्तु प्रतिवादी तं विषयं जानन् सः अर्थान्तरं कल्पयति, तद्वाक्छलम् इति। तत्र सन्दर्भः एवं वर्तते। कश्चन विद्यार्थी अस्ति, अस्मादृशः एव, सः निर्धनः, कुत्रचित् एतादृशसभायां नूतनं कम्बलमेकं दत्तं, नाम किं शालुवा किमपि एकं दत्तं। तर्हि तत्र एवं व्यवहारः सञ्जातः, नवकम्बलोऽयं माणवकः अथवा छात्रः इति किञ्चित् नवकम्बलकः इति किमपि आगतं। तर्हि एतत् प्रतिवादी, भोः अयं दरिद्रः वर्तते, अस्य निकटे एकः अपि कम्बलः नास्ति, कथं वा नवसङ्ख्याकाः, नाम अष्टोत्तर, नवशब्दस्य अर्थद्वयम्, अष्टोत्तरम् एकमधिकं नव, उपदश कम्बलाः कथम् आगमिष्यन्ति, एतन्न शक्यते एव खलु इति सः पृच्छति चेत् इदं भवति वाक्छलं। वक्तुः अभिप्रायः नूतनकम्बले वर्तते, किन्तु प्रतिवादी तत् जानन्नपि कथञ्चित् ततः तस्य दृष्टिं प्रसारयितुम्, अन्यत्र प्रसारयितुं सः नवत्वसङ्ख्याविशिष्टकम्बलवैशिष्ट्यं प्रकृते छात्रे न सम्भवत्येव, भवद्भिर्यदुक्तं तत् साधु नास्ति इति किमपि वदति चेत् वाक्छलम्। एवं रीत्या बहूनि उदाहरणानि अस्माभिः द्रष्टुं शक्यते। इदानीन्तन वार्ताप्रसारमाध्यमेषु सर्वदा सायङ्काले छलमुपयुज्यैव सर्वदा दूषयन्ति।
जैमिनीयमलं धत्ते रसनायाम् अयं द्विजः जैमिनीयम् अलं धत्ते इति एनफ इत्यर्थे सफिशियेंटली इत्यर्थे अलम् इति प्रयुक्तम् अयं मलं जैमिनीयमलं धत्ते रसनायाम् अयं द्विजः इति अर्थं स्वीकृत्य अय्यो अयं अश्लीलार्थं प्रयुक्ते इति कथनं तादृशं सर्वं तत्सर्वं वक्रीकरणम् इति यद्यत् वयमिदानीं लौकिकभाषायां शृणुमः तत्र सर्वत्रापि प्रायशः वाक्छलस्यैव प्रयोगः भवति। इदानीं द्वितीयं छलम् अस्ति सामान्यच्छलम् इति। अस्य सूत्रमेवं वर्तते सम्भवतोऽर्थस्य अतिसामान्यवचनात् असम्भूतार्थकल्पना सामान्यच्छलम्। अत्रापि असम्भूतार्थकल्पना एव, किन्तु रीतिः किञ्चित् विलक्षणा वर्तते। तत्र सम्भवतोऽर्थस्य अतिसामान्ययोगात् इति वर्तते। अहम् एकम् उदाहरणं वदिष्यामि। अत्र कश्चन ब्राह्मणः वर्तते। सः बहु परिश्रमं कृत्वा गुरुकुलादिकं गत्वा बहु अध्ययनं कृत्वा किञ्चित् विद्यार्जनं कृतवान्। एवमेव गुरोः सकाशे वसतीत्यतः मन्त्राद्यनुष्ठानं करोति, किञ्चित् कर्माद्यनुष्ठानं करोति। तादृशं पुरुषम् उद्दिश्य विद्याचरणसम्पन्नोऽयं ब्राह्मणः अहो खल्वसौ विद्याचरणसम्पन्नः। अहो खल्व అంటే तस्य माहात्म्यम् अपि प्रदर्शयति कश्चन वादी। कञ्चित् अन्यं ब्राह्मणं प्रदर्श्य अयं विद्या आचरणसम्पन्नः, विद्यासम्पन्नः आचारसम्पन्नश्च अयं ब्राह्मणः इति। तत्र अस्य माहात्म्ये न तु ब्राह्मण्यं तत्र प्रयोजकं, सः ब्राह्मणः इत्यतः तस्य माहात्म्यम् इति न वदति वाक्ये। तस्य बहु परिश्रमः वर्तते, शुश्रूषा वर्तते, तपः वर्तते, तत्सर्वम् अस्ति। अत एव इदानीम् अयम् उन्नते स्थाने वर्तते इति वक्तुम् अयम् आरभते। किन्तु प्रतिवादी किं वदति, किं ब्राह्मण्यं केवलम् अस्य प्रयोजकं, तर्हि व्रात्योऽपि स्यात् विद्याचरणसम्पन्नः। व्रात्यः नाम कश्चन संस्कारहीनः, नाम यः सन्ध्यावन्दनमपि न करोति तस्य व्रात्यः इति नाम धर्मशास्त्रादिषु प्रसिद्धं वर्तते। सः किं कृतवान्, इदानीं ब्राह्मण्यमेव माहात्म्ये प्रयोजकम् इति किञ्चित् वक्रीकृत्य अतिसामान्ययोगात्, पूर्वमुक्तं खलु अतिसामान्ययोगात्, अतिसामान्यधर्मः अत्र वर्तते ब्राह्मण्यम्। इतोपि विशेषाः बहवः धर्माः वस्तुगत्या ब्राह्मणस्य तस्य वैशिष्ट्यम् उपपादयन्तः सन्ति। तत्सर्वं विस्मृत्य, नाम तत्सर्वं मनसि न स्वीकृत्य केवलं ब्राह्मण्यमेव स्वीकृत्य तर्हि व्रात्योऽपि स्यात् विद्याचरणसम्पन्नः इति यदा वदन्ति तत् सामान्यच्छलं, जनरलैजेशन् इति आङ्ग्लभाषायां यत् क्रियते, बहु जनरलैस् कृत्वा नाम तत्र ब्राह्मणत्वम् अस्यापि अस्ति तस्यापि व्रात्यस्यापि अस्ति इति कारणेन विद्याचरणसम्पत्तिः तस्यापि अस्ति इति स्यात्, व्रात्यस्यापि विद्याचरणसम्पन्नत्वं स्यात्। तेन भवता यद् गौरवं पूर्वस्य कृतं तद् अस्यापि कर्तव्यं भवेत् इति किञ्चित् करोति छलेन। इदं भवति सामान्यच्छलम् इति। अस्यापि बहुधा प्रयोगाः उदाहरणानि सर्वत्र दृश्यन्ते एव। ये बहुषु उन्नतसंस्थासु वर्तन्ते ते प्रतिनित्यम् एतादृश सामान्यच्छलस्य दृष्टान्तानि पश्यन्ति। तर्हि लोके सामान्यच्छलस्य एवं वाक्छलस्य बहुधा दृश्यते। इदानीं तृतीयं छलं वर्तते उपचारच्छलम् इति। అంటే ధర్మవికల్పనిర్దేశే అర్థసద్భావప్రతిషేధः ఉపచారच्छలం। ధర్మవికల్పనిర్దేశే अर्थसद्भावप्रतिषेधः उपचारच्छलम्। उपचारच्छलम् इदानीम् एकः प्रतिषेधः इत्यागतः, नाम एतन्न सम्भवति इत्येतादृशव्यवहारः उपचारच्छलं भवति। कुत्र इति चेत् यत्र क्वापि वादी शक्त्या कञ्चित् विषयं बोधयितुं तस्य तात्पर्यं वर्तते। प्रतिवादी लक्षणया प्रतिषेधति,
प्रतिषेधं करोति चेत् तादृशसन्दर्भे उपचारच्छलम् इति। अत्र धर्मविकल्पनिर्देशे, धर्मविकल्पः नाम शक्त्या कश्चन अर्थः, लक्षणया अन्यः अर्थः, तत्र विकल्पनिर्देशः सम्भवति, योग्यता वर्तते यत्र तत्र अर्थसद्भावप्रतिषेधः, भवद्भिः उक्तः अर्थः अत्र न सम्भवति इति, वाक्यार्थयोजना एव न सम्भवति इति सः वदति। यथा गङ्गायां मत्स्यः इति कश्चन प्रयोगः वर्तते। गङ्गापदस्य शक्त्या गङ्गातीरम् एव वस्तुगत्या अभिलक्षितं वादिना। प्रतिवादी तत्र लक्षणां स्वीकृत्य, गङ्गापदस्य गङ्गातीरे लक्षणां स्वीकृत्य, गङ्गातीरे जीवन् मत्स्यः, मत्स्यः यः जीवति सः न भवितुमर्हति खलु, तत्र वाक्यार्थसमन्वयः एव न सम्भवति खलु इति प्रतिषेधति चेत् अयम् उपचारच्छलः। एवमेव मञ्चाः क्रोशन्ति, तस्य वस्तुगत्या वादिनः अभिप्रायः लक्षणया वर्तते, मञ्चस्थपुरुषाः शब्दं कुर्वन्ति इति तात्पर्येण सः मञ्चाः क्रोशन्ति इति वदति। किन्तु प्रतिवादी तत्र पुनः शक्तिवृत्तिं स्वीकृत्य, मञ्चपदस्य मञ्चः एव अर्थः इति स्वीकृत्य, स्वाभाविकतया मञ्चाः कथं वा शब्दं जनयन्ति, तन्न सम्भवति। अयमपि वस्तुगत्या इदानीं पार्लमेण्ट् मध्ये इदानीमेव सद्यः कश्चन विवादः जातः, तत्र वयं यदि पश्यामः त्रयाणामपि उदाहरणानि लभ्यन्ते, सुष्ठु लभ्यन्ते। वस्तुगत्या तथापि वाक्यार्थः कदाचित् कर्तुं शक्यः। एतादृशव्यवहारे कुत्र वाक्छलमस्ति, कुत्र सामान्यच्छलं वर्तते, कुत्र उपचारच्छलं वर्तते इत्यपि स्वीकर्तुं शक्यते। एवं तर्कशास्त्रे अस्माकं न्यायदर्शने विशिष्य वादेनैव तत्त्वसंस्थापनं सत्यसंस्थापनं करणीयमित्यतः वादस्य महत्स्थानं वर्तते। तस्य काण्ट्रास्ट् रूपेण, नाम किं वादे न युज्यते इति ज्ञातुम् अस्माभिः जल्पे वितण्डायाञ्च परिश्रमः करणीयः। यदा च प्रतिवादी जल्पवितण्डासु प्रवर्तते तर्हि अस्माभिः वादे एव संस्थापनीयमिति नास्ति, अस्माभिः जल्पे वितण्डायाञ्च गत्वा प्रतिपक्षं सम्यक् प्रताड्य पुनः अस्माकं सत्यसंस्थापनं करणीयमिति तत्र शैली दृश्यते। इदानीं सः छलं करोति, यत्किमपि छलं सः प्रतिवादी करोति चेत् भवद्भिरपि पुनः तत्र किं करोति नास्ति, निग्रहस्थानम् इति एकमस्ति। एतदनन्तरं निग्रहणं नाम अपजयहेतुः इत्यर्थः। यदि कश्चन प्रतिवादी छलं करोति चेत् तद् मया ज्ञायते चेत् मया वक्तव्यं, भो भवता छलं क्रियते इति निग्रहणं करणीयं। तत्र प्रतिज्ञाहानिः, प्रतिज्ञासन्न्यासः, प्रतिज्ञान्तरम् इत्येवं रीत्या 22 निग्रहस्थानानि विद्यन्ते। तद् मया अभिज्ञातव्यं भवति। यदि मया न ज्ञायते तर्हि अहं पराजितः भवामि, तथा वर्तते। एतत् सर्वं ज्ञातव्यं, यतोहि सर्वे ऋजुमार्गेणैव व्यवहारं कुर्वन्ति इति नास्ति इत्यतः अस्य माहात्म्यं। किम् आचार्य? न श्रूयते। तदेव आम् आम्, सर्वत्र जल्पवितण्डा एव भवति, सर्वदा जल्पवितण्डा एव। अतः वादस्य जयो न वादिनः, वादबलं नास्ति, वादिबलमेव भवति। छलस्य प्रयोजनं तावत् वचनविघातः, अर्थविकल्पमुपत्या वचनस्य विघातः। एवमेव आचार्येण उक्तमस्ति, सामान्यछले अन्यदुदाहरणमपि वर्तते, सम्भवन्ति अस्मिन् क्षेत्रे शालयः इति। तत्रैव नाम तत्र सामर्थ्यं वदामः वयं, भूमेः सामर्थ्यं वदामः, शालयः उत्पद्यन्ते इति कारणेन तथा नास्ति। शालयः नाम अङ्कुराः, अङ्कुराः वस्तुगत्या अङ्कुराः बीजे भवन्ति। अस्माकं प्रयोजनं तावत् बीजस्य कथनं नास्ति, क्षेत्रस्य प्राधान्यं, तदेव सामान्यछलमिति। अतः तथा अस्ति। अवकाशं दत्तवद्भ्यः सर्वेभ्यः नमस्काराः, आचार्येभ्यश्च नमस्काराः।